मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। वैयाकरणसिद्धान्तकौमुदी द्वितीयखण्ड अव्ययीभावसमासप्रकरणं। समर्थः पदविधि पदसंबंधी यो विधिः स समर्थाश्रितो बोध्यः। प्राक्कडारात् समासः कडाराः कर्मधारये इत्यतः प्राक् समास इत्यधिक्रियते। सः सुपा सः इति योगो विभज्यते। सुबन्तं समर्थेन सह समस्यते। योग विभागस्येष्टसिद्ध्यर्थत्वात् कतिपयतिगन्तोत्तरपदोऽयं समासः स च छन्दस्येव पर्यभूषयत अनुव्यचलत्। सुपा सुप्सुपा सह समस्यते। समासत्वात् प्रातिपदिकत्वं सुपो धातु प्रातिपदिकयोः एतयोः अवयवस्य सुपो लुक् स्यात् भूतपूर्वे चरट् इति निर्देशात् भूतशब्दस्य पूर्वनिपातः पूर्वं भूतो भूतपूर्वः इवेन समासो विभक्त्यलोपश्च जीमूतस्येव अव्ययीभावसमासः। अव्ययीभावः अधिकारोऽयम् अव्ययं विभक्ति समीप समृद्धि इत्यर्थाभावात्तया सम्प्रति शब्द प्रादुर्भाव पश्चाद्यथानुपूर्व्य यौगपत्य सादृश्य संपत्ति साकल्यान्तवचनेषु अव्ययम् इति योगो विभज्यते। अव्ययं समर्थेन सह समस्यते सो अव्ययीभावः। प्रथमानिर्दिष्टं समास उपसर्जनं। समासशास्त्रे प्रथमानिर्दिष्टम् उपसर्जनसंज्ञं स्यात्। उपसर्जनं पूर्वं समासे उपसर्जनं प्राक् प्रयोज्यम् एक विभक्ति चा पूर्वनिपाते विग्रहे यन्नियत विभक्तिकं तदुपसर्जनसंज्ञं स्यात् न तु तस्य पूर्वनिपातः। गोस्त्रियोरुपसर्जनस्य उपसर्जनं योगो शब्दः स्त्रीप्रत्ययान्तं च तदन्तस्य प्रातिपदिकस्य ह्रस्वः स्यात्। अव्ययीभावश्च इत्यव्ययत्वं नाव्ययीभावादुदोन्तपञ्चम्या अदन्तात् अव्ययीभावात् सुपो न लुक् तस्य तु पञ्चमीं विना अमादेशश्च स्यात्। दिशयोर्मध्येपदिशं क्लीवाव्ययं त्वपदिशं दिशोर्मध्ये विदिक् स्त्रियाम् इत्यमरः। तृतीया सप्तम्योर्बहुलम्। अमरकोश की जो पंक्ति है वो ऐसे क्लीवाव्ययं त्वपदिशं दिशोर्मध्ये विदिक् स्त्रियाम् इति अमरः। तृतीया सप्तम्योर्बहुलम्। अदन्तात् अव्ययीभावात् तृतीया सप्तम्योर्बहुलम् अम्भावः स्यात्। अपदिशम् अपदिशेन अपदिशम् अपदिशे बहुलग्रहणात् सुमद्रम् उन्मत्तगंगम इत्यादौ सप्तम्याः नित्यम् अम्भावः। विभक्ति इत्यादेरयम् अर्थः। विभक्ति इत्यादेः अयम् अर्थः। विभक्त्यर्थादिषु वर्तमानम् अव्ययं सुबन्तेन सह समस्यते सो अव्ययीभावः। विभक्तौ तावत् हरौ इत्यधि हरि सप्तम्यर्थस्यैवात्र द्योतको अधि हरि घी अधि इत्यलौकिकं विग्रहवाक्यम् आत्मनिपातेन अभिहितेऽप्यधिकरणे वचनसामर्थ्यात् सप्तमी। अव्ययीभावश्च अयं नपुंसकं स्यात्। ह्रस्वो नपुंसके प्रातिपदिकस्य गोपायतीति गाः पातीति वा गोपाः तस्मिन् नित्यदि गोपं समीपे कृष्णस्य समीपम् उपकृष्णं समयाग्रामं निकषालङ्काम् आराध्वनादित्यत्तु नाव्ययीभावः। अभितः परितः अन्यारात् इति द्वितीया पञ्चम्योर्विधानसामर्थ्यात्। मद्राणां समृद्धि सुमद्रं यवनानां वृद्धिर्दुर्यवनं विगतः हृद्धिर्वृद्धिः मक्षिकाणाम् अभावो निर्मक्षिकं हिमस्य अत्ययो हिमस्यात्ययो अतिहिमं या हिमस्य अत्ययो अतिहिमं हिमस्य अत्ययः अतिहिमम्। अत्ययो ध्वंसः निद्रा सम्प्रति न युज्यते इत्यति निद्रम् इत्यति अतिनिद्रम् इति अतिनिद्रम् इत्यति अतिनिद्रं नहीं इति अतिनिद्रम्। हरि शब्दस्य प्रकाश इति हरि विष्णोः पश्चात् अनुविष्णु पश्चात् शब्दस्य तु नायं समासः ततः पश्चात् संस्यते ध्वंस्यते इति भाष्यप्रयोगात्। योग्यता वीप्सा पदार्थान् तीर्थसादस्यानि यथार्था अनुरूपं रूपस्य योग्यम् इत्यर्थः। अर्थम् अर्थं प्रति प्रत्यर्थं प्रतिशब्दस्य वीप्सायां कर्मप्रवचनीय संज्ञा विधान सामर्थ्यात् तद्योगे द्वितीया गर्भं वाक्यमपि शक्तिमनतिक्रम्य यथाशक्ति हरे सादृश्यं स हरि वक्ष्यमाणेन सहस्य सह ज्येष्ठस्यानुपूर्व्येणेत्यनुज्येष्ठं ज्येष्ठस्य आनुपूर्व्येण इति अनुज्येष्ठं चक्रेण युगपद इति विग्रहे अव्ययीभावे च काले सहस्य सह स्यात् अव्ययीभावे न तु काले स चक्रं काले तु सः पूर्वाह्नं सदसः सख्या सखी यथार्थत्वेनैव सिद्धे पुनः सादस्य ग्रहणं गुणभूतेऽपि सादृश्ये यथा स्यादित्येवम् अर्थं स्यादित्येवम् अर्थं।
छत्राणां सम्पत्तिः सछत्रं वृद्धेराधिक्यं समृद्धिः अनुरूप आत्मभावः सम्पत्तिरिति भेदः तृणमपि परित्यज्य सतृणमत्ति साकल्येनेत्यर्थः न त्वत्र तृणभक्षणे तात्पर्यम् अन्ते अग्निग्रन्थपर्यन्तमधीते साग्नि यथा सादृश्ये असादृश्य एव यथा शब्दः समस्यते तेनेह न यथा हरिस्तथा हरः हरेरुपमानत्वं यथा शब्दो द्योतयति तेन सादृश्य इति वा यथार्थम् इति वा प्राप्तं निषिध्यते यावदवधारणे यावन्तः श्लोकास्तावन्तोच्युतप्रणामाः यावत् श्लोकं सुप्रतिनात् मात्रार्थे शाकस्य लेशः शाकप्रति मात्रार्थे किं वृक्षं प्रति विद्योतते विद्युत् अक्षशलाका संख्याः परिणाम द्युतव्यवहारे पराजय इवायं समासः अक्षेण विपरीतं वृत्तमक्षपरि शलाकापरि एकपरि विभाषा अधिकारोऽयम् एतत् सामर्थ्यादेव प्राचीनानां नित्यसमासत्वं सुप्सुपा इति तु न नित्यसमासः अव्ययम् इत्यादि समासविधानज्ञापकात् अपपरिवहिरञ्चवः पंचम्या अपविष्णु संसारः अपविष्णोः परिविष्णोः बहिर्वनात् प्राग्वनात् आङ्मर्यादाभिविध्यो एतयोः आङ् पंचम्यन्तेन वा समस्यते सोऽप्ययीभावः आमुक्तिसंसारः आमुक्ते आवालं हरिभक्तिः आवालेभ्यः लक्षणेनाभिप्रति आभिमुख्ये आभिमुख्यद्योतकावभिप्रति चिह्नवाचिना सह प्रागवत् अभ्यग्निशलवा पतन्ति अग्निमभि प्रत्यग्नि अग्निं प्रति अनुर्यत्समया यं पदार्थं समयाद्योत्यते तेन लक्षणभूतेनानु समस्यते सोऽव्ययीभावः अनुवनमशनिर्गतः वनस्य समीपं गत इत्यर्थः यस्य छायामः यस्य दैर्ध्यमनुना द्योत्यते तेन लक्षणभूतेनानुः समस्यते अनुगंगम वाराणसी गंगाया अनु गंगादैर्घ्यसरसदैर्घ्योपलक्षितेत्यर्थः तिष्ठत् गुप्रभृतीनि च एतानि निपात्यन्ते तिष्ठन्ति गावो यस्मिन् काले स तिष्ठत् गु दोहनकालः आयति गवम् इत्यादि इह सत्रादेशः पुंवद्भावविरहः समासान्तश्च निपात्यते पारे मध्ये षष्ट्या वा पारमध्यशब्दादौ षष्ट्यन्तेन सह वा समस्येते एदन्तत्वं चानयोर् निपात्यते पक्षे षष्ठी तत्पुरुषः पारे गङ्गादानय गङ्गापारात् मध्ये गङ्गात् गङ्गामध्यात् महाविभाषय वाक्यमपि गङ्गायाः पारात् गङ्गायाः मध्यात् संख्यावंश्येन वंशो द्विधा विद्यया जन्मना च तत्र भवो वंश्यः तद्वाचिना सह संख्या वा समस्यते द्वौ मुनि वंश्यौ द्विमुनि व्याकरणस्य त्रिमुनि विद्या तद्वतां भेदविवक्षायां त्रिमुनि व्याकरणम् एकविंशति भारद्वाजं नदीभिः सह संख्या प्राग्वत् समाहारे चायमिष्यते सप्तगंगम द्वियमुनम् अन्यपदार्थे च संज्ञायाम् अन्यपदार्थे विद्यमानं स्वन्तं नदीभिः सह नित्यं समस्यते संज्ञायां विभाषाधिकारेऽपि वाक्येन संज्ञानवगमादिह इत्यनुमासः उन्मत्तगङ्गं नाम देशः लोहितगङ्गं समासान्ता इत्यधिकृत्य अव्ययीभावे षट्प्रभृतिभ्यः शरदादिभ्यश्च स्यात् समासान्तोऽव्ययीभावे शरदः समीपम् उपसर्गं प्रतिविपाशं शरद्विपाश अनस मनस उपानः देवहिमवत् अनुडुः दिश दृश विष चेतस्त्यद तद यद कियत जराया जरसश्च उपजरसं प्रतिपर समनुभ्योक्षणः यस्येति च प्रत्यक्षम् अक्षणः परम इति विग्रहे समासान्त विधान सामर्थ्यात् अव्ययीभावः परोक्षे लिट् इति निपातनात् परस्यौकारादेशः परोक्षं परोक्षाक्रिया इत्यादि तु अहर्ष आद्यचि समक्षम अनवक्षम अनश्च अन्नन्तात् अव्ययीभावात् टच् स्यात् नस्तद्दिते नान्तस्य भस्यटे लोपः स्यात् तद्दिते उपराजम् अध्यात्मं नपुंसकादन्यतरस्याम् अन्नन्तं यत्क्लीवं तदन्तात् अव्ययीभावात् टज् वा स्यात् उपचर्मम् उपचर्म नदी पौर्णमास्याग्रहयणीभ्यः वा टच् स्यात् उपनदम् उपनदी उपपौर्णमासम् उपपौर्णमासी
उपाग्रहायणम् उपाग्रहायणि झयः जयन्तात् अव्ययः अवाट्यजवा स्यात् उपसमिधम् उपसमित गृहेश्च सेनकस्य गृह्यन्तात् अव्ययः अवाट्यजवा स्यात् सेनकग्रहणं पूजार्थम् उपगिरम् उपगिरि इति अव्ययभावसमासप्रकरणम्। केवल यहाँ पर मूल पाठ किया गया है। यदि उच्चारण में कुछ लौकिक भेद हो सकता है परंपरा अनुसार कि दक्षिण भारत साइड कुछ अलग बोला जाता हो, उत्तर भारत साइड कुछ अलग, पूर्व भारत साइड कुछ अलग, पश्चिम भारत साइड कुछ अलग, तो उस परंपरा भेद का अपनी परंपरा के अनुसार पालन करना है। फिर भी यदि कहीं किसी को लगता है कि गलत है तो अपना टिप्पणी कमेंट करके बता सकता है, कोई दिक्कत नहीं। धन्यवाद। जय हिंद, जय भारत।